सामान् जज्ञरे छन्दाग्नं जज्ञरे तस्मादसायदा तस्मादस्वाजायन्त एके च भया ददाः गावो जज्ञरे तस्माद्धाता अधावयः यत्पुरुषं वेदतः कदिधा व्यकल्पयन् भङ्ग्यमस्य कौ बाहो कवोरुपाधा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृतः ऊरोदसद्वैस्याः पद्भ्यागं सोद्र अजायत मुखादिजातः चक्षुस्सूर्योऽजायत इन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्यासीदन्तरिक्षं श्रेष्ठो समवर्तत पद्भ्यां भूमितः श्रोत्रात् तथा लोकाहम् अहल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा पुब्धनिधास्ते धाता पुरस्ताज्जमुजादहार चक्रप्रविद्वान् विदिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते गणाहं महिमानश्च झन्ते यत्र पूर्वे साध्यासन्ति देवाः भूतप्रेमैरश्च विश्वकर्मणः समवर्तधाति तस्य स्तुष्टा विदद रूपमेधि तत्पुरुषस्य विश्वमाधानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं परस्तात् तमेवं विद्वानमृत इह भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरः परिधानं योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा संवसे रीष्मशैलक्ष्मे जपत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूप अस्सनो व्यात्तम् इष्टं मनुषाणा अवं मनुषाणा सर्वं मनुषाणा वेंकटेशं ननादो ननाद सदा वेंकटेशं नमामि नमामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ वेंकटेशं ननादो ननाद सदा वेंकटेशं स्मरामि स्मरामि हरे वेंकटेश प्रसीद प्रसीद प्रियं वेंकटेश प्रयच्छ प्रयच्छ